तमता भागं जगीर्षते अभागमग्ने भगवानग्ने भागिनं गुरो भाग्यदेवतायै नमः। ओम वेदा देवी दुर्वाणा नमः विश्वादेवता समरस्य त्वया दृष्टानुगमाना गुरुक्तां बृहत्त्वमेव विनते श्रीयाः त्वया दृष्टऋषिर्भवति वित्तया ब्रह्मा गतश्री गतत्वया त्वया दृष्टश्चित्रं द्रविणोदमेधरे महेन्द्रो देवी सरस्वती मेधां मे अश्विनामुष्टरस्रजा अप्सरादया मेधा गन्धर्वे दैवी मेधा सरस्वती सावान् मेधा सुरभिर्जुषतां स्वाहा मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगतीरगम्या ऊर्जस्वती वयसा भिन्नमाना मेधा सुप्रतीकाजुलन्ना मयि मेधां मयि प्रजां मयि यज्ञस्तेजोदधातु मयि मेधां मयि प्रजां मयि इन्द्रयन्द्रयन्द्रधातु मयि मेधां मयि प्रजां मयि सूर्यो प्राजोदधातु। ओम श्रद्धया विश्वमिजरे श्रद्धया विनदे राम भगस्वभक्तमे वजसा वेदयामसे प्रियग्वश्रद्धे तदा प्रियग्वश्रद्धे सदा प्रियं भोदेषु यद्वसो प्रियमोदितं हृदि यथा देवा असुरेषु श्रद्धामुग्रेषु यज्ञे एवं भोदेषु यद्वसो अस्माकमुदितं हृदि श्रद्धां देवा यजमानाः वायुगो वा उपासते श्रद्धां हृदयनागोप्य श्रद्धया हूयते हविः श्रद्धां प्रातर्हवामहे श्रद्धां मध्यं दिनं वरे श्रद्धां सूर्यस्य हिमृजे श्रद्धे श्रद्धावये हवा श्रद्धा देवानधिपस्ते श्रद्धा विश्वनिरञ्जवत् श्रद्धां वामस्य मातरम् अविनावर्धयामसे ब्रह्मयज्ञानं प्रथमं व्रतात् विषेवरसुहृतो वेद आवः सपुत्र्यामुपमास्य विष्टा स्वतश्चयो निवसतश्चविवः पिता विराजामृतभोजगीणाम् अन्तरिक्षं विश्वरूपा विवेद ब्रह्मणेरभ्यर्चन्य वत्सम् ब्रह्मदण्डं ब्रह्मणा ब्रह्मदेवानजनयत ब्रह्म विश्वमिदं जगद ब्रह्मणा निर्मितं ब्रह्म ब्राह्मण आत्मा अन्तरस्मिन् दिवे लोकाः अन्तर् विश्वमिदं जगद ब्रह्मैव भूतानां ज्येष्ठम् येन पौर्णविस्वर्धितं ब्रह्मदेवाश्रयस्त्रिपुंसः ब्रह्मन्निन्द्रः प्रजापति ब्रह्मन् हविष्वा भूतानि नाभिभान्तः समाहितः ततस्र आशा प्रदरं त्वग्नयः इमन्नो यज्ञन्वयतु प्रदानम् कृतं भिन्नं न जनको सवेरम् ब्रह्म सनिध्वत्याहुयेराम् आगावोऽत्मन्नुतभद्रमक्रन् श्रीरङ्गघोषे रणयन्वस्मे प्रजापति पुरुरूपा गृहस्यो
इन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वने पृणते च शिक्षते उपेददाभिनः स्वं मुरायते भूयो भूयो रविमिदस्य वर्धयन् अभिन्ने खिल्ले निदधादिदे भयम् नदानशम्भि नदबाधितस्करः नैनामित्रो व्यतिरादधर्षति देवाविष्टयाभिर्यजते ददाति च जोगित्वाभिः स च देवो वदिस्सः नतार्वारेणवकाटोऽश्नुते न सर्गस्कृतमुपयन्ति ता अभि पूर्वायमपयन्तस्य दानो गाभो मर्त्यस्य वितरन्त्येद्वरः गाभो भगो गाभ इन्द्रो मे अचाद गावः सोमस्य प्रथमस्य भक्ष्यः इमाया गावः स्वजनास इन्द्रः इच्छामि धृधा मनसा चिदिन्द्रम् योऽयं गावो मेधयथा गृहञ्चित् अष्टैनं चित्रणसा सुप्रतीकम् भद्रं ग्रहं गृणत भद्रराजः बृहद्वो वय उच्यते सभासु प्रजापति सूर्यवसविषति शुद्धा अपस्व प्रमाणे पिबन्ति वावस्तेन ईशतमाघटमूसः परिवोहेति रुद्रस्य वृन्द्यात् उपेतमुपवर्जनम् आसोडूपवृक्षता उपर्णभस्य रेतसि उपेन्द्रतमवीर्ये ओम हिरण्यशृंगं वरुणं प्रपद्ये तीर्थं मे देयातयः यन्मया भुक्तमसाधूनेभ्यश्च प्रलिन्द्रः यन्मे मनसा वाचा कृतं तन्न इन्द्रो वरुणो बृहस्पतिर्सखा च वनं पुनः पुनः नमो दये सुमते नमः इन्द्राय नमो वरुणाय नमो नमोऽभ्यः यदवां क्रोरं यदहेजं यदशान्तं तदपगच्छतात् याचनाददेवानाद्यच्च उग्रा प्रतिग्रहात् तन्नो वरुणो राजा पाणिनाह्यववर्षतो सोऽहं पापो विरतो निर्मुक्तो मुक्तकिल्बिषः दानस्य पृष्ठमारुह्य गच्छेत् ब्रह्मसलोकताम् यश्चाप्सु वरुणस्य पुरात्वकमर्षणः इमं मे गङ्गे यमुने सरस्वती शतविधृष्टो मवों भजतापरुष्ण्या असिक्रिया मरुदुर्धे वितस्तया शृणुक्या सुषोमया ऋतं च सत्यं चाभीधातमसोऽध्यजायत ततो रात्रिरजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधिसंवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य विशतो वशी सूर्या चन्द्रमसो धाता यथा पूर्वमगयत दिवं च पृथ्वीं चान्तरिक्षमथो सुवः यत्पृथिव्या गुणस्वमान्तरिक्षे विरोदसे इमाकस्तथापो वरुणः पुरात्वकमर्षणः पुनन्दो वसवः पुरातो वरुणः केन भूतस्य मध्ये भुवनस्य गोप्ता येन पुण्यकृतान्
द्यावा पृथिव्या हिरण्मयगुं सगुंश्रितगुं सुवः सहस्रवत्सकं जिषाधे आर्द्रं ज्वलति ज्योतिरामस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहं माञ्जहामि स्वाहा अकार्यकार्यवगेमेस्तेन प्रोढामरुतल्पमखमर्षणस्तस्मात् पापात् प्रमुच्यते रजो भूमिस्त्वमां रोदयस्व प्रवहन्ति चीराः आर्द्रान् समुद्रः प्रथमे विधर्वन् जनयन् प्रजा भुवनस्य राजाः वृषा पवित्रे अधिसानो अव्ये रहस्वो वावृधे सुबान इन्दुः ॐ शन्नो मित्रः शं वरुणः शन्नो भवद्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्ता अवगतो माम् अवतु वक्तारम् ॐ शान्तिः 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 व्याख्यास्यामः वर्णस्वरः मात्राबलम् सामसन्धानः इत्युक्तः शीघ्राध्यायः दीक्षां पञ्च सह नौ यशः सह ब्रह्मवर्चसम् अथातः सर्वहिताय उपनिषदं व्याख्यास्यामः पञ्चमधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् तामहं सगुंहिता इत्याचक्षते अथाधिलोकम् पृथिवीपूर्वरूपम् द्यौरुत्तररूपम् आकाशः सन्धिः वायुः सन्धानम् इत्यधिलोकम् अथाधिज्योतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपः सन्धिः वैद्युतः सन्धानम् इत्यधिज्योतिषम् अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्देवास्युत्तररूपम् विद्यासन्धिः प्रवचनपुं सन्धानम् इत्यधिविद्यम् अथाधिप्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननपुं सन्धानम् इत्यधिप्रजम् अथराहनः पूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इतीवामहासगुंहिता य एवमेता महासगुंहिता व्याख्याता वेद सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यश्छन्दसा विभवो विश्वरूपः छन्दोऽव्याजमृतात् सम्बभूव
यमेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ओषोऽसि मेधया वेदः मे भोगाय आवहं देवि सन्वाना कुर्वाणा चेरमात्मनः हेमभगावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह वसुभिः सह स्वाहा ब्रह्मचारिणः स्वाहा विभायन्तु ब्रह्मचारिणः स्वाहा तपायन्तु ब्रह्मचारिणः स्वाहा प्रभायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशोदने सा निस्वाहा श्रेयानवस्य सोऽसा निस्वाहा अप्रविशान स्वाहा अप्रविश स्वाहा अस्मिन् सहस्रनागे निवगाहन्द्वयमृजे स्वाहा यथा प्रवदायन्ते यथा मासाहर्जरम् एवं मां ब्रह्मचारिणः चातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रभाभाहि प्रभवद्यस्व भूर्भुवस्सु एतास्तिस्रो व्याहृदयः चतुर्थीं माहाचमस्य प्रवेदयते मह इति तद्ब्रह्मा स आत्मा अन्यन्या देवताः पृथिवा अयं लोकः भुव इत्यन्तरिक्षं सुवरिद्यसो लोकः आदित्यादित्यः आदित्येन वाव सर्वे लोका महीन्द्रे भूरिदिवा अग्निः भुव इति वायो सुभरिद्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगं शिवहीन्द्रे भूरिति वार्चः भुव इति सामानि सुवरिति यजो वंशे मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीन्द्रे भूरिति वै प्राणः पानः सुवरिति व्यानः आदित्यन्नम् अन्नेन वाव सर्वे प्राणा महीन्द्रे तावा एताश्चतस्रश्चतुर्था चतस्रश्चतस्रो व्याहृदयः ಯಾರದು ಬ್ಯಾಗು ಜಾಯ ಮುತ್ತು ಸೌಂಡ್ ಮಾಡಬೇಕು ಇದೆಲ್ಲ ಎಲ್ಲ ओम चतस्रश्चतस्रो व्याहृदयः आयो वेद स वेद ब्रह्म सर्वेऽस्मै देव बलिमावहन्ति स य एषोऽन्तर्हृदय आकाशस्मिन्मयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके जलेन स्तन इव बलम्बते
सेन्द्रयोने यत्रासौ केशान्तो विवर्तते व्यपोह्य शीर्षकपाले यदेकं विपावनं ಈಗ ಎಲ್ಲಿ ಆಗುತ್ತೆ ಕೇಬಲ್ ಆ ಕಡೆ ತುಂಬ ಸರಿ ಆ ಕೇಬಲ್ ಆಗಿರ್ತಾವ ಅದು ಇಟ್ಬಿಟ್ರೆ ಅಡಿಗೆ ಆ ಕಡೆ ಸ್ವಲ್ಪ ॐ सज एषो वरादय आकाश तस्मिन्नयं मनोमयः मृतोर्मयः अन्तरेण तालुके य एवस्तन इव बलं वदे सेन्द्रयोनिः यत्रासो केशान्तो विवर्तते व्यपोह्य शीर्षकपाले घोरित्यग्नौ प्रतिष्ठति भव इति वायो विद्ये वह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पते श्रोत्रपतिर्विज्ञानपते एतत्ततः भवते आकाशशरीरं ब्रह्म सत्यात्मप्राणारामं मरानं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास पृथिव्यन्तरिक्षान्योर्दिशोभान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाशात्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो ज्ञानोपान उदानः चक्षुश्रोत्रम् मनोवाक् चर्मभागं चक्षुस्तावास्थिमज्जा एतदधिविधाय ऋषिरवोचत् वां तं वा इदगुं सर्वम् वां तेनैव वां तत्त्वस्पृणोतीति ओमिति ब्रह्मा ओमितीदगुं सर्वम् ओमित्येतदनुकृते अस्मवा नित्याश्रावयन्ते ओमिति सामानि गायन्ते ओम सोमिति शस्त्राणि शगुंसन्ते ओमित्यर्थर्यः प्रतिघरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौते ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रभक्षन्नाह ब्रह्मोपाप्तभानीते ब्रह्मैवोपाप्नोति कृतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च क्षमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अदितयश्च स्वाध्याय प्रवचने च मानसं च स्वाध्याय प्रवचने च प्रजातस्वाध्याय च रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचारातीथ तप इति तपो नित्यः पौरुषिष्टे स्वाध्याय प्रवचने एवेति नाकामोद्गल्यः तद्धि तपस्तद्धि तपः अहस्य रेरिव कीर्तिः पृष्ठं गिरेरिव
ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणं सवर्चसम् सुमेधा अमृतोक्षिता इदृशं कोर्वेदानुवचनम् वेदमनोच्चाचार्यों देवासिनमनुशास्ते सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः कार्याय प्रियं धनमाहृत्य प्रजातन्तुं मा व्यवच्छेत्सेः सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्येन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान् प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नोऽन्यतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नोऽन्यतराणि एके चास्मच्छ्रेया पुंसो ब्राह्मणाः तेषान्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् धिया देयम् धिया देयम् संविदा देयम् अथयदि ते कर्मविचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणाः सम्मर्षिणः युक्ता अयुक्ताः परोक्षा धर्मकामास्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः तथाभ्याख्यातेषु ये तत्र ब्राह्मणाः युक्ताः युक्ताः परोक्षा धर्मकामास्युः यथा ते तेषु वर्तेरन् तथा देशवर्तेथाः येन आदेशः येन उपदेशः येन वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् तन्नो मित्रः संवरुणः तन्नो वर्वर्यः तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि सत्यं वदिष्यामि तन्मामस्तु तद्वक्तारम् आवीर्वाम् आवीर्वक्तारम् ॐ शान्ति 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 ॐ भुवनस्य मध्ये नागस्य पृष्ठे महतो महीयान् शुक्रेण ज्योतिर्गुंसितमनुप्रविष्टः प्रजापतिश्चरति गर्भे यस्मिन्निदं सञ्च विचैति सर्वं यस्मिन् देवा अधिविश्वे निषेदो तदेव तदु भव्यमा इदं तदक्षरे परमे व्योमन् येनाव्रतं खञ्चलिवञ्चलीन्द्रियेणादित्यस्तपति तेजसा भ्राजसा च यवन्दस्वमुद्रे कवयो मयन्ति यदक्षरे परमे प्रजा सोदीतो येन जीवान् व्यजसर्ज भूम्याम् यशतीभिः पुरुषान् वशोमश्च विवेश भूतानि चराचराणि अतः परं नान्यरणीयसमं विवरावात् परं महतो महान्
ಎಲ್ಲ ಪೂಜೆ ಮಾಡೋದು तदेव शुक्रमृतन्द्रम् अजलापस्य प्रजापतिः सर्वे निमेधादज्ञरे विद्युतः पुरुषादधि कलामहोत्ताश्चाहोरात्राश्च अर्थमासावासाऋतवः संवत्सरश्चकल्पन्ताम् सहावप्रभुगे उभे दिने अन्तरिक्षमतो सुवः नैलमूर्ध्वन्मतिर्यं चन्द्रमध्ये हरिदग्रपद कश्चन तस्य नाम महत्यशः न तिष्ठतिरूपमस्य न चक्षुषा पश्यति कष्टनेनम् रामनीशामनसाभिकृत्वाय एनं विदुरमृतास्ते भवन्ति अभ्यः सम्भूतो हिरण्यगर्भ इत्यर्थो एष हि देवः प्रतिशाख सर्वा पूर्वो हि जातः स उदर्भे अन्धः विजायमानः स जनिष्यमानः प्रत्यङ्गभास्तिष्ठति विश्वतो मुखः विश्वदश्चक्षरुद विश्वतो मुखा विश्वतो हस्तौद विश्वतस्वात् सम्बाहुभ्याम् नमति संवदत्रेर्यावा पृथिवी जनयन् देव एकः वेदस्तस्पश्चन् विश्वा भुवनानि विद्वान् यत्र विश्वम् भवत्येकनेणम् यस्मिन्निदगुं सञ्च विजयिपुं सहोतः क्रोधश्च विभुः प्रजासो प्रतद्वोचे अमृतन्व विद्वान् सर्वो निहितं गुहासो वेणिपदानेता गुहासु यस्तद्वेद सवितुः विदासत स नो बन्धुर्जनिता स विधाता धामानि वेदभुवनानि विश्वा यत्र देवा अमृतमानश येथावान्यभ्यैरयन्त परित्यावा पृथिवी यन्ति सद्यः परिलोकान् परिदिशः परिसुवः ऋतस्तदपश्चत्तदभवत् प्रजासु परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो प्रजापतिः प्रथमजारुतस्यात्मनो सम्बभूव सदसस्वतिमद्भुतम् प्रियमिन्द्रस्य काम्यम् स्वयं मेधामयासिषम् पुत्रीभ्यस्वजातवेदोपघ्नन्यरतिम् मम वचोपश्चमावह जीवनम् च दिशो दिशा मानाहिकं सेजातवेदो गामश्वं मुरणं जगत अभिप्राणागरिष्ठिया मा परिपादय पूर्वस्य विद्मसाक्षास्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् पूर्वाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् विद्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो
नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णपुष्पाय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे वाज्यधिकराय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् आत्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् सहस्रपरमा देवी शतमूला शताम्बुरा सर्वमोहरतु मे पापं दूर्वारुः स्वप्ननाशिनी काण्डात् प्रहन्ते परधारी देवानो दूर्वे प्रतनुशास्त्रेण शतेन या शतेन प्रतनाशि सहस्रेण विरोहसि तस्यास्ते देवी षडगे विधेमः विलापयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरे चारयिष्यामि रुद्रस्वमां पदे पदे गोमृद्धेर्भरणी गोमचारिणी उद्धृता शिवराजेन कृष्णेन चतुर्बाहुना दिगे हनमे पावन्मया दुष्कृतं कृतं प्रकृतिगे ब्रह्मदत्तासि आश्यपेनाभिवन्दिता प्रकृतिगे देहि मे पुष्टिं त्वयि सर्वं प्रतिष्ठितम् प्रकृतिगे प्रतिष्ठिते सर्वं तन्मे निर्णुत प्रकृतिगे त्वया हतेन पापेन गच्छामि परमां पदम् इंद्रभयामहे तदनामयन्द्रजी ममवन्सच्चिदवदन्न ओदये विद्विनो विमृतायहे विश्वस्वतिर्रुद्रः विमृतावशे विषेन्द्रः पुरये धनस्वस्तिना अभयङ्करः स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूर्णा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टने स्वस्ति नो बृहस्पतिर्नवागो आपान्धवन्यः प्रबलप्रधर्माचरिष्यमे वाञ्छरुमागुम्रजेशे सोमो विश्वान्नथसावनानिनार्वागिन्द्रं प्रतिमारानि देभो ब्रह्मविद्यानं प्रथमं पुरस्ताद्विषेमतः सुरुचो वेदावा रुद्रियास्य विश्वाः सदश्रयो निमसदश्चमिवा स्योनाक्षरिभवानक्षरानिवेशने यच्छादशर्वसप्रथा नित्यपुष्पाङ्गरीषिणे ईश्वरे गुं सर्वभूतानां भक्वये श्रियम् श्रीः मे भजतो लक्ष्मी मे नश्यतो विष्णुभावे देवा छन्दोभिर्वान् लोकानभ्यजयन् महामुनिरावन्द्रमाहुष्षोडशी धर्मयच्छतो स्वस्ति नो भद्रमाकरा दुहन्द्वपानियोऽस्मान् द्वेष्टे सोमानप्रस्सरणं ब्रह्मणि ब्रह्मणस्पदे रक्षेवन्तं यहोषितं ध्रुवन्ते राजा वरुणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् पर्वतैवाभिजाचरिः इन्द्रैवेह ध्रुवस्पृष्ठा इहाराष्ट्रमधारय अभितिष्ठव्रतं यतः अधरे सन्तु सत्त्ववः इन्द्रवः वृत्रहातिष्ठा देवीं वाल्मदन्यन्त देवाः तां विश्वरूपाः पसको वदन्ति सा नो मन्त्रेषु तोर्जन्दुकानां धेनुर्वागस्मानुपयुक्तैको अयं मुहूर्तस्मुहूर्तोऽस्तु भवन्तु महान्तो न गृह्णन्तु सुप्रतिष्ठितमस्तु अक्षर सिलसिला पोट्टुंगा मणिगिरी तट्टु ओम तत्सत् श्रवणम्
शुभकर्म आरंभ मुहूर्तः शुभमुहूर्तः अस्त्विति भवन्तः महान्तः अनुगृह्णन्तु। सर्वेभ्यः देवेभ्यः ब्राह्मणेभ्यः नमो नमः। अशेषे हे परिषत् भवत् पादमूले मया समर्पितां इमां स्वर्णमयीं दक्षिणां यत्किञ्चित् दक्षिणां यथोक्त दक्षिणामपि ताम्बूलं च स्वीकृत्य आसेतु हिमाचल अन्तर्वर्तिनां सर्वेषां भारतीय महाजनानां सहकुटुम्बे सर्वाभीष्ट सिद्ध्यर्थं चिन्तित मनोरथ अवाप्यर्थम् अखिलाण्डकोटि ब्रह्माण्ड नायकस्य अकार उकार मकार ओंकार प्रणवाकार स्वरूपस्य सृष्टिस्थिति संहार अनुग्रह देवतायाः पंचकृत्य कारणायाः जगद्भुवे वचद्भुवे विश्वभुवे रुद्रभुवे अग्निभुवे च सर्वशक्ति स्वरूपिण्याः जगन्माता ललिता महात्रिपुरसुन्दरी पराभट्टारिकायाः परम अनुग्रह कृपाकटाक्ष सिद्ध्यर्थं श्री गुरोः श्री शिरडी साईनाथ स्वामिनः परिपूर्ण कृपाकटाक्ष सिद्ध्यर्थं महागणपति शिवन गणपति त्रिपुरा भैरवी सदाशिव नेपाल पशुपति पशुपतिनाथ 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 शर्मणः पशुपतिनाथ देवतायाः परम अनुग्रह कृपाकटाक्ष सिद्ध्यर्थं विशेषतः गोत्र कौण्डिन्यगोत्रोद्भवस्य नक्षत्रम् उत्तराधारा नक्षत्रे मकर राशौ जातस्य श्रवणः मम मन्ये। विशाखा नक्षत्रे तुला राशौ जातायाः देवसेना नाम्न्याः मम पत्न्याः मूला नक्षत्रे धनुर्राशौ जातस्य श्रेया नाम्न्याः मम याः। शतभिष नक्षत्रे कुंभराशौ जातस्य शशांक कृष्णमूर्ति शर्मणः मम कुमारस्य। श्रवण नक्षत्रे मकर राशौ जातायाः कमला नाम्न्याः मम जनन्याः। शतभिष नक्षत्रे कुंभराशौ शेषाद्रि शर्मणः मम ज्येष्ठ भ्रातुः आवयोः सहकुटुम्बयोः सबन्धु वर्गयोश्च वेदोक्त दीर्घायुष्य सिद्ध्यर्थं अपमृत्यु परिहारार्थं तत् संबंधीभूत आध्यात्मिक आदिदैविक नवनव जनित जनिष्यमान सकलविध उपद्रव निवृत्त्यर्थं क्षिप्र आरोग्य मनःप्रसाद भाग्य सिद्ध्यर्थं श्री ललिता महात्रिपुरसुन्दरी देवतायाः महागणपत्यादि पशुपतिनाथ जगद्गुरोः श्री शिरडी साईनाथ देवालयस्य प्रथम वार्षिक प्रतिष्ठापन कुंभाभिषेक दिन परम अनुग्रह कृपाकटाक्ष सिद्ध्यर्थं देवतायाः पदे पदे देवता सान्निध्यत सिद्ध्यर्थं यथासंभव द्रव्यैः स्वः करिष्यमान श्री वार्षिक प्रतिष्ठापन दिन पूजाराधन तदंगत्वेन अस्मिन् दिने महागणपति हवन आदित्यादि नवग्रह पुरस्सर
महासरस्वती स्वरूपिणी चंडिका परमेश्वर्याः महायज्ञ पूजाराधन सायंकाले श्री विद्या नवावरण पूजा आराधन कर्म कर्तुं तदंगम विघ्नेश्वर पूजादि कर्म कर्तुं च योग्यता सिद्धि भवति अनुग्रहाणाम्। क्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं ध्यायेत् सर्वविघ्नोपशान्तये। ओं भूः ओं ओं तदेव लग्नं सुदिनं तदेव ताराबलं चंद्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपतेः अंघ्रियुगं स्मरामि। करिष्यमाणस्य कर्मणः निर्विघ्नेन परिसमाप्त्यर्थम् आदौ विघ्नेश्वर पूजां करिष्ये। आदौ विघ्नेश्वर पूजां करिष्ये। अक्षय अप उपस्पृश्य ओं गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्तवस्तं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिस्तेतसादनम् अस्मिन् हरिद्राबिम्बे सुमुखं विघ्नेश्वरं महागणपतिं स्मरामि ध्यायामि आवाहयामि। तन्न सिंहासनं समर्पयामि। अंजिवाटी जल पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि भूर्भुवस्सुवः स्थापयामि स्नानानन्तरम् आचमनीयं समर्पयामि। यज्ञोपवीतार्थम् अक्षतान् समर्पयामि। दिव्यश्री परिमल गन्धान् धारयामि। गन्धानाम् उपरि हरिद्रा कुङ्कुमचूर्णं समर्पयामि। पुष्पमालां समर्पयामि। पुष्पैः पूजयामि। ओं सुमुखाय नमः ओं एकदन्ताय नमः ओं कपिलाय नमः ओं गजकर्णकाय नमः ओं लंबोदराय नमः ओं विकटाय नमः ओं विघ्नराजाय नमः ओं विनायकाय नमः ओं धूमकेतवे नमः गणाध्यक्षाय नमः ओं बालचन्द्राय नमः ओं गजाननाय नमः ओं वक्रतुण्डाय नमः ओं शूर्पकर्णाय नमः ओं हेरम्बाय नमः स्कंदपूर्वजाय नमः सिद्धिमहागणपतये नमः। नानाविधपरिमलपत्रपुष्पाणि समर्पयामि। दशांगं गुग्गुलं धूपं सुगंधं सुमनोहरम् आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां। विघ्नेश्वराय नमः धूपमाग्रापयामि। प्रत्यक्षदीपं दर्शयामि। धूपदीपानन्तरम् आचमनीयं समर्पयामि। ओं भूर्भुवस्सुवः भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं द्वर्ते देवसवितप्रसवामृतं भवतु। मृतोपस्त्रमसि स्वाहा। ओं प्राणाय स्वाहा अपानाय स्वाहा यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा। मधु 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 विघ्नेश्वराय नमः। नैवेद्यस्थाने दाडिमे फलं रक्तकदली फलं महानैवेद्य निवेदयामि। निवेदनानन्तरम् आचमनीयं समर्पयामि। भूर्भुवस्सुवः पूगीफलसमायुक्तं नागवल्लिदलेरितं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यतां। विघ्नेश्वराय नमः कर्पूरताम्बूलं समर्पयामि। समस्तोपचारान् समर्पयामि। ओम नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः। विघ्नेश्वराय नमः सर्वमंगलप्राप्त्यर्थं सर्वपराधक्षमापणार्थम् आनन्दकर्पूरनीराजनं दर्शयामि। नीराजनानन्तरम् आचमनीयं समर्पयामि। रक्षां धारयामि। ओं योपान् पुष्पं वेद पुष्पवान् प्रजावाहन् बहुमान् भवति। चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावाहन् बहुमान् भवति। वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विघ्नेश्वर महाभाग सर्वदेव नमस्कृता। गजाननं कर्म निर्विघ्नं कुरु मे सदा। अगजान्न पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। विघ्नेश्वराय नमः वेदोक्तमन्त्रपुष्पाञ्जलिं स्वर्णपुष्पाञ्जलिं समर्पयामि। प्रार्थना कुर्मः प्रदक्षिणनमस्कारान् समर्पयामि। सर्वेष्वासीनः
ಪವಿತ್ರ ತುಳಸಿ ನಾನು ಪುಷ್ಪದ ಕಿಲ मकर रासो जातस्य कृष्णमूर्ति शर्मणः मम विशाखा नक्षत्रे तुला रासो जातायाः देवसेना नान्याः मम धर्मपत्न्याः मूलनक्षत्रे धनुर्रासो मूलनक्षत्रे धनुर्रासो जातायाः श्रेया नाम्याः शतभिः नक्षत्रे कुम्भरासो जातस्य शशांक शर्मणः मम कुमारस्य श्रवण नक्षत्रे मकर रासो जातायाः कमला नाम्याः मम जनन्याः शतभिः नक्षत्रे कुम्भरासो जातस्य शेषाद्रि शर्मणः मम ज्येष्ठ भ्रातुः आवयोः सह कुटुम्बयोः सबन्धु वर्गयोश्च वेदोक्त दीर्घायुष्य सिद्ध्यर्थम् अपमृत्यु परिहारार्थं तत् संबंधीभूत आध्यात्मिक आदिदैविक नवनव जनित जनिष्यमान सकलविध उपद्रव निवृत्त्यर्थं क्षिप्र आरोग्य मनःप्रसाद भाग्य सिद्ध्यर्थं श्री महागणपति पशुपतिनाथ गुरोः शिरडी साईनाथ परम अनुग्रह कृपाकटाक्ष सिद्ध्यर्थं ललिता महात्रिपुर सुंदरी पराभट्टारिकायाः परिपूर्ण कृपाकटाक्ष सिद्ध्यर्थं चंडिका परमेश्वर्याः प्रसादेन मम जन्मपत्रिका जातकरीत्या यो दोषः समजनि तद्दोष परिहारार्थं त्रिंशांश षष्ट्यंश भावांश अष्टकवर्ग चक्रवसात् सांघातिक सानुदायिक ग्रह उपग्रह भावग्रह अरिष्टग्रह मारकग्रह क्रूरग्रह क्षांतिग्रह क्षणिकग्रह संयोग वीक्षण अर्थपाद दृष्टि लत्तावध वैनाशिक प्रत्यरव्यज षट वर्गण रूप देह भाव चक्रवसात् ध्यूणलिप्त अरिष्ट अष्टम मारक नीचस्थान स्थितानां मान्दी धूम केत्वादीनांच जनित जनिष्यमान सकलविध उपद्रव निवृत्त्यर्थं मम उद्योगस्थाने व्यापार रीत्या सकलविध हितदृष्टि अहितदृष्टि परदृष्टि सर्पदृष्टि पंचकदृष्टि अनुकूलदृष्टि आश्चर्यदृष्टि इत्यादि सकलविध दृष्टिबाधानां निवृत्त्यर्थं हितशत्रु अहितशत्रु वंचकशत्रु अनुकूलशत्रु आश्चर्यशत्रु इत्यादि सकलविध शत्रुबाधा निवृत्त्यर्थं परैः कृत करिष्यमान सूचित भावित आगामि वर्तमान वर्तिष्यमान सकलविध उपद्रव निवृत्तिपूर्वक सर्वरोग निवारणार्थं पादादि केशपर्यन्त सर्वरोग निवृत्त्यर्थं परैः कृत करिष्यमान सकलविध मंत्र तंत्र यंत्र विषचूर्ण आभिचार प्रयोगादि समस्त दोष निर्हरणार्थं मम उद्योगस्थाने अति महान्वित उद्योग धनक वस्तुवाहनादि सकल ऐश्वर्यकर अभिवृद्ध्यर्थं मम कुमार कुमार्याः सर्वविद्या पारंगतत्व परीक्षा विषये अति उन्नत उत्तम प्रथम श्रेणी अवाप्यर्थं वार्षिक महोत्सव प्रतिष्ठापन स्वकरिष्यमान श्री विद्या हवन सायंकाले श्री विद्या चक्रार्चन निलय ललिता महात्रिपुर सुंदरी परिपूर्ण कृपाकटाक्ष सिद्ध्यर्थं यथासंभव ब्राह्मणैः सह अन्योन्य साहाय्येन महागणपति नवग्रह देवता चंडिका परमेश्वरी पूजा आराधन जप होम कर्म करिष्ये यत्किंचित् गृह प्रीति दानं च अद्य करिष्ये तेन परमेश्वरीं प्रीणयामि इंग कैल दर्वी
महागणपते नमः। समस्त उपचारान् समर्पयामि यथा सुखं यथा स्थानं प्रतिष्ठापयामि। शोभनार्थे क्षेमाय क्षत्रस्य राजा वरुणोऽधिराजः नक्षत्राणागुंशतविषक्वशिष्टः तौ देवेभ्यः कृणतो दीर्घमायुः महागणपति प्रसाद फलसिद्धिरस्तु। मनी मूड वाटी जलाव हिरण्यगर्भ गर्भस्थं हेमबीजं विभावसो अनंत पुण्यफलतं अतः शांतिं प्रयच्छमे मया संकल्पित वार्षिक प्रतिष्ठापन महोत्सव पूजाराधना महागणपत्यादि समस्त देवता चंडिका परमेश्वरी आदि समस्त देवता पूजा आराधना आरंभ मुहूर्त लग्नापेक्षया आदित्यादीनां नवानां ग्रहाणां आनुकूल्यता सिद्ध्यर्थं ये ग्रहाः शुभेतर स्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यंत अतिशय शुभफल प्रदायुक्त सिद्ध्यर्थम् इदं यत्किञ्चित् हिरण्यं सदक्षिणाकं सदाम्बूलं ब्राह्मणाय तुभ्यमहं सम्प्रदते नमः नमः। ओम तत्सत्। आदित्याय च सोमाय मंगलाय बुधाय च गुरु शुक्र शनिभ्यश्च राहवे केतवे नमः। ब्रह्मा मुरारिः त्रिपुरः अंतकश्च भानुशशि भूमिसुतः बुधश्च गुरश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मंगलानि। आदित्यादि नवग्रह देवताः प्रीयन्ताम्। मया संकल्पित महागणपत्यादि श्री विद्या नवावरण पूजा सहित चंडिका परमेश्वरी श्री विद्या हवन सकल कर्म अधिकारार्थम आचार्य त्वां प्रणीमि व्रतोऽस्मि करिष्यामि। जप होमार्थम ऋत्विजः वहावृणे यूयम् अन्योन्य साहाय्येन समस्त देवता पूजा आराधना जप होम कर्म कुर्वन्ताम्। Sonavale Patna. Om
ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इंद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चंद्रमास्तं ब्रह्मोद्भवस्वं गणादीं भूरमच्चार्य वर्णादीं स्तरन्दं नमस्कारः परतरः अर्धेन्दुदिनं तारेण उद्धं एतत्त्वमवस्वरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् चान्द्ररूपम् बिन्दुरुत्तररूपम् ज्ञानसन्धानम् सगम्यकासन्धे शैलागणेश विद्या गणवर्धे विचरगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं बालमङ्गलकारिणम् उदं च वरदं हस्ते विभ्राणं मोदकध्वजं रक्तलम्बोदरं शोककर्णकं रक्तवाससं रक्तगन्धानलिप्तं रक्तपुष्पैः सुभूषितं भक्तानुगम्यं देवं जगत्कारणमत्तदम् आविर्भूतं च दृष्टादौ प्रकृतेः पुरुषात् परम् एकं ध्यायति आदित्यं स योगी योगिनां वरः ओम नमो भ्रातपतये नमो गणपतये नमो गणपतये नमस्ते नमोदराय एकदन्ताय विघ्ननाशने शिवसुताय श्रीवरवरदमूर्तये नमः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षमसे त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं जगतं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मे सत्यं वच्मे अवक्तं माम् अवक्तारम् अवश्रोतारम् अववादारम् अवजादारम् अवानोजानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवदोर्ध्वात् अवाध्यात् सर्वतो मां भाय भाय समन्तात् त्वं वाङ्मयस्त्वं जन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयिलयमेष्यते सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलोनुभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवरो गणादीं भूरमच्चार्य वर्णादीं सदन्तं नमस्कारः परतरः अर्धेन्दुरधिरं तारेण रुद्धं एतत्त्वमनस्वरूपम् गकारः पूर्वरूपम् अकारोऽध्यारोपम् अनुस्वारश्चान्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगम्यकासन्धे श्रीरागणेन विद्या गणकर्णे विचर्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं बालमङ्गलकारिणम् हृदं जगदं हस्ते बिभ्राणं मोदकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्षवाससं दत्तगन्धाञ्जलिग्रातं रक्तपुष्पैः सुभूषितं
भक्तानुगम्यनं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्टादो प्रकृते पुरुषोत्परम् एवं जायते यो नित्यं स योगे योगिनां वरः ओम नमो गणाधिपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुरंबोधराय एकदन्ताय विघ्ननाशिने सुताय श्रीवरवरदमूर्तये नमः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं मर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मे सत्यं वच्मे अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोदानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठते सर्वं जगदिदं त्वयि लयमेष्यते सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलोर्भः त्वं चत्वारि पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वायोगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्त्वं गणादीं पूर्णोच्चार्य गणादीं तदन्तरं मनस्कारस्परधरः अद्वैतरचितम् कारेण वृद्धम् एतत्तव मनस्वरूपम् कारः पूर्वरूपम् कारो मध्यमरूपम् मनस्वारश्चान्यरूपम् बिन्दरुत्तररूपम् नादः सन्धानम् सन्नदासन्धे सैरागणेन विद्या गणगर्भे निजगायत्री छन्दः श्रीमहागणपतिर्देवताम् ॐ गणपतये एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं बालमङ्गलधारिणं हृदं च वरदं हस्ते बिभ्राणं मोदकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुभूषितं भक्तानुगम्यनं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्टादो प्रकृतेः पुरुषात्परम् एवं जायते यो नित्यं स योगी योगिनां वरः ॐ नमो गणाधिपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुरंबोधराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरवरदमूर्तये नमः गणपतये त्वमेव प्रत्यक्षं सत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं मर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मे सत्यं वच्मे अवत्वं माम् अवतारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्त्वस्तिष्ठते सर्वं जगदिदं त्वयिमेष्यते सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलोर्भः पञ्चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं
त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्व परोम् गणादीन् पूर्वमुच्चार्य वर्णादीन् सहस्रम् अनस्वारस्वरः अर्थेन्द्रजलम् आरेण रुद्धम् एतत्तो मनस्वरूपम् यकारः पूर्वरूपम् अकारो मध्यमरूपम् अनस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहितासर्थे वेदागणेश विद्या गणकर्ले गायत्री छन्दा श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्।